श्री हरि शरणम, श्री हरि शरणम, श्री हरि शरणम। हाँ बोलो। यथा सादृश्ये। यथा सादृश्ये सूत्र है यथा इत्यस्य असादृश्ये अर्थे गम्यमाने समासः किमुच्यते? पठतु। असादृश्य एव यथा शब्दः समस्यते। पुनः एक बारम। असादृश्य एव यथा शब्दः समस्यते। असादृश्ये एव असादृश्ये एव यथा शब्दः समस्यते। अत्र यथा इत्यस्य अर्थः सादृश्यार्थकः इति सर्वे जानन्ति। सादृश्यार्थकत्वेन यथा इत्यस्य पदार्थस्य बोधः इति सर्वे जानन्ति। ह्यः परह्यः वा पठितमपि यथार्थाः विप्सा योग्यता अनतिवृत्ति सादृश्य एतेषु अर्थेषु यथार्थाः इति कथ्यन्ते। तस्मात् यथा इत्यस्य अर्थः सादृश्यार्थकत्वेन स्वीकारे सति अत्र सूत्रे उच्यते यथा सादृश्ये इत्यनेन सूत्रेण असादृश्ये अर्थे गम्यमाने असादृश्ये एव यथा इत्यस्य समासः सुबन्तेन सह संगच्छते। अर्थात सादृश्यं निषिध्यते। सादृश्यार्थं विहाय असादृश्ये एव यथा इत्यस्य समासः सुबन्तेन सह। पठतु। तेनेह न। तेन इह न भवति। कुत्र? यथा हरिस् तथा हरः। यथा हरिस् तथा हरः। तेन इह न अर्थात असादृश्ये एव यथा शब्दः समस्यते इत्यर्थ स्वीकारे अनेन सूत्रेण अत्र न भवति। कुत्र न भवति? यथा हरिः तथा हरः। यथा हरिः तथा हरः येन प्रकारेण यद्धर्मावच्छिन्नत्वेन हरिः वर्तते तद्धर्मावच्छिन्नत्वेन तत्प्रकारत्वमेव हरः इति। अत्र सादृश्यमेव वर्तते। यथा हरिः यथा सादृश्यवान् हरिः तद्धर्मवान् हरः इति। तस्मात् अत्र न भवति समासः। अतएव तेन इह तथार्थ स्वीकारेण यथा हरिः तथा हरः इत्यत्र न भवति। किमुच्यते? पठतु। यथा सादृश्ये असादृश्य एव यथा शब्दः समस्यते तेनेह न यथा हरिस् तथा हरः हरेः उपमानत्वं यथा शब्दो द्योतयति। यथा शब्दः किं द्योतयति? यथा शब्दः हरेर उपमानत्वम्। उपमान उपमेय हरे सादृश्यं वर्तते। कः वर्तते? हरः। यथा हरिः वर्तते तद्वदेव हरः इति। तर्हि कस्य सादृश्यम् अत्र स्वीक्रियते? कस्य सादृश्यं स्वीक्रियते? गजेंद्र, कस्य सादृश्यं स्वीक्रियते? हरः इत्यस्य हरेः उपमानत्वं सादृश्यम्। यथा हरिः तथा हरः। अत्र हरेः उपमानत्वम् इति लिखितं। किं लिखितं तत्र पुस्तके? हरेः उपमानत्वं यथा शब्दो द्योतयति। हरेः उपमानत्वं यथा शब्देन द्योतयति इत्यनेन हरेः सादृश्यत्वं कुत्र? हरः इत्यत्र। अर्थात सादृश्यं हरेः इत्यस्य स्वीक्रियते। कस्य स्वीक्रियते? हरिः। हरेः अर्थात हरि इत्यस्य। तस्मात् हरि यथा वर्तते
तद्वदेव हरः तर्हि हरेः उपमानत्वम् तर्हि उपमेयः कः हरः इति तर्हि अत्र सादृश्य कस्य सादृश्यत्वं हरे इत्यस्य अर्थात हरि इत्यस्य अवगतं न वा आम् आम् अवगतम् भाषया काचित् बाधा बाधते न किमपि बाधा न बाधते रावेन्द्रः जी गुरुजी नावगच्छति गुरुजी एक बार तो बता दीजिए नावगच्छति यद् वदामि यद् वच्मि अग्रे पठतु तेन सादृश्य इति वा यथार्थ इति वा प्राप्तं निषिध्यते तेन किं भवति अत्र यथा हरिस्तथा हरः इत्यत्र हरेः उपमानत्वं संगच्छते तस्मात् अत्र सादृश्यमेव स्वीकृत्य अत्र समासस्य प्राप्तिः आसीत् सादृश्यत्वं यदि स्वीक्रियते यतोहि यथा इत्यस्य अर्थः सादृश्यत्वेन अर्थः स्वीक्रियते तस्मात् यदि सादृश्यत्वेन अर्थः स्वीक्रियते तर्हि अत्र समासस्य प्राप्तिः तस्य समासस्य प्राप्तौ सत्यां निषेधः इति कृत्वा सादृश्यत्वं वा प्राप्ते सति निषिध्यते असादृश्य इति पदेन असादृश्य इति पदेन किं क्रियते अत्र निषिध्यते यथा हरिस्तथा हरः इत्यत्र समासः न भवति तदेव लिखितं पठतु तेन सादृश्य इति वा यथार्थ इति वा प्राप्तं निषिध्यते सादृश्य अर्थे प्राप्ते सति प्राप्तौ सत्यां निषेधः इति परिकल्पना सर्वत्र जायते व्याकरण शास्त्रे तस्मात् असादृश्य इति निषेधार्थकं पदं स्वीकृत्य अत्रापि निषिध्यते यथा सादृश्य इति गम्यमाने सति अत्र असादृश्ये पदे एव निषेधः संगच्छते अवगतम जी गुरुजी इसी को एक बार हिंदी से बता दीजिए यथा सादृश्य यह जो सूत्र है इस सूत्र में असादृश्य इति पद निषेधात्मक पद है यह निषेधात्मक पद ही बता रहा है कि यत्र कुत्रापि प्राप्तौ सत्यां निषेधः यथा इत्यस्य अर्थः सादृश्ये अर्थे स्वीक्रियते योग्यता विप्सा नतिवृत्ति सादृश्य इति तस्मात् सादृश्य अर्थ को स्वीकार करके प्राप्ति होने के कारण ही यहाँ पर निषेध किया गया है असादृश्य के माने असादृश्य में यथा इत्यस्य समासः न भवति असादृश्ये एव यथा इत्यस्य समासः सादृश्य समासः न भवति तत् किं प्रमाणं तत्र प्रमाणं वर्तते यथा हरिस्तथा हरः यद्धर्मावच्छेदकेन यद्धर्मावच्छिन्नत्वेन हरिः वर्तते तद्धर्मावच्छिन्नत्वेन हरः हरः इत्यस्य तात्पर्यं महादेवः हरिः इत्यस्य तात्पर्यं विष्णुः यद्धर्मवान् हरिः वर्तते तद्धर्मवान् हरः इति तस्मात् अत्र हरि इत्यस्य उपमानत्वं तस्य उपमेयत्वं हरः इत्यस्य स्वीक्रियते सादृश्य जो है हरि का आप ले जा करके हर में ले जा रहे हैं हरि के समान है हर तो जिस तरह से हरि के समान है यथा हरि वर्तते येन प्रकारेण हरि तेनैव प्रकारेण प्रकार वचने थाल तो येन प्रकारेण हरि तत्प्रकारमेव हरः तो सादृश्य अर्थ यहाँ पर बोध होने के कारण
यथा इत्यस्य समासः यथा हरिस् तथा हरः इत्यत्र न भवति, है ना, तेन इह न का तात्पर्य और प्रमाण है असादृश्य एव समासः इति यथा शब्दस्य। उसके बाद कहा कि हरे उपमानत्वम, ठीक है ना, हरि का उपमान, क्योंकि उसी का सादृश्य आप हर में ले जा रहे हैं, तो सादृश्य अर्थ हरि का होने के कारण यहाँ पर यथा का होने के कारण यहाँ पर समास की प्राप्ति का निषेध किया गया असादृश्य पद के द्वारा। इसलिए कहा सादृश्यम अत्र द्योतते, जब सादृश्य यहाँ द्योतित हो रहा है तो असादृश्य इति पदेना निषिध्यते। कहाँ निषिध्यते? समासः, ठीक है ना, समास का निषेध कर दिया गया है, इसीलिए असादृश्य इति पदम यथा असादृश्य सूत्र में दिया गया है, ठीक है ना। अगर असादृश्य पद नहीं दिया होता तो यथा हरिस् तथा हरः इत्यादि स्थल में तो समास हो जाता, फिर बहुत बड़ी आपत्ति आती है ना। तो इसलिए यह निषेध करने के लिए ही विशेष रूप से सादृश्य में नहीं अपितु असादृश्य में ही समास गम्यमान है, इसलिए असादृश्य इति पदम स्वीक्रियते। समझ में आया अब? जी जी। संस्कृतेन न अवगच्छति? अवगच्छति, किमपि हिंदी माध्यमेन अत्यंत सरल भाषायां मस्तिष्के आगच्छति। तर्हि किं करणीयं? संस्कृतेन न वक्तव्यं? वक्तव्यं। पठतु अग्रे। यथा सादृश्य असादृश्य एव यथा शब्दः समस्यते तेनेह नाम यथा हरिस् तथा हरः हरेः उपमानत्वं यथा शब्दो द्योतयति तेन सादृश्य इति वा यथार्थ इति वा प्राप्तं निषिध्यते। यावद् अवधारणे अन्यत् सूत्रमागतम्। यावत् इति अव्ययपदम् इत्यपि वक्तुं शक्यते। यावत् इत्यस्य समासः सुबन्तेन सह अवधारणे अर्थे गम्यमाने सति यत् परमाणं किं यत् तत्र वतु प्रत्ययः भवति परिमाणार्थे, यत् तद् एतेभ्यः परिमाणे वतु, तत्र यत् परिमाणं परिमाण अर्थे यावान्, यावत् शब्दः यावान् इति रूपं भवति, तस्मादेव यावत् इत्यस्य सुबन्तेन सह समासः कदा भवति? अवधारणे अर्थे गम्यमाने। किं लिखितं? पठतु। यावदवधारणे यावन्तः श्लोकाः तावन्तो अच्युत प्रणामाः यावत् श्लोकम्। यावत् श्लोकम्, यावत् श्लोकम् संधिर्भवति अत्र। यावत् श्लोकम्, यावत् श्लोकम् इत्यस्य तात्पर्यं यावन्तः श्लोकाः, यावन्तः श्लोकाः तावन्तः एव अच्युत प्रणामाः। अच्युतः इत्युक्ते सति कृष्णः, अच्युत इत्युक्ते सति गोविन्दः। गोविन्दस्य प्रणामः कियत् वर्तते? यावत् श्लोकस्य उपस्थिति, यथा विष्णु सहस्रनाम इत्युक्ते सति यावत् विष्णु सहस्रनाम इत्यस्मिन् पाठक्रमे यावत् श्लोकाः सन्ति तावदेव अच्युतस्य प्रणामः नाम संकीर्तनं भवति। तदग्रे तु न उल्लंघनं संकीर्त्य अन्ये वदन्ति वा। जितना विष्णु सहस्त्र नाम में जितना भगवान का नाम लिया गया है, जिन श्लोकों में, उतने ही श्लोक तक भगवान का प्रणाम किया जाता है। उस श्लोक के आगे तो भगवान का प्रणाम श्लोक के द्वारा नहीं किया जाता।
तो यावन्तः इति परिमाणं द्योतयति, अवधारणार्थकत्वेन परिमाणम्, अवधारणम् इति सुनिश्चितं वर्तते कि इस श्लोक तक ही अच्युत कृष्ण विष्णु इत्यादि को प्रणाम किया जा रहा है, इसके आगे प्रणाम जो है नहीं होगा। तो एक निर्धारण हो गया, जितने श्लोक हैं उतने श्लोक तक ही अच्युत को प्रणाम किया। तो अवधारण अर्थ हो गया ना, अवधारण अर्थ गम्यमान होने के कारण यहाँ पर यावंत श्लोकाः तावत अच्युत प्रणामाः, इस तरह करके यावत श्लोकम, यह जो है यावत शब्द का श्लोक शब्द के साथ क्या किया है, समास किया है। अंतर इतना है, अवधारण अर्थ को स्वीकार करके, अवधारण अर्थ को ही स्वीकार करके यह प्रमाण यहां पर हम स्वीकार करते हैं इसी समस्त पद में। बोलो। यदि अवधारण को स्वीकार नहीं करेंगे तो फिर अवधारण यदि न स्वीक्रियते तर्हि कश्चन पुरुषः कश्चन देवदत्तः जितना दिया उतना खा लिया। अवधारणे किम इत्युक्ते सति यदि अवधारण इति पदम न स्वीक्रियते, यथा दत्तम तावत भुक्तम, कोई लिमिट ही नहीं है। हिंदी में बोलूं, जितना दे रहे हो उतना ही खा रहा है। तत्र अवधारणमेव नास्ति, तर्हि यावत् दत्तम तावत् भुक्तम कश्चन देवदत्तः, अत्रापि समासस्य आपत्तिः, अत्रापि समासस्य आपत्तिः। यत्र अवधारणार्थत्वेन यावत् शब्दः न स्वीक्रियते तत्रापि आपत्तिः। अवधारणमेव नास्ति, तत्र काचित् बाधा एव न बाधते, कोई बाधा ही नहीं, कोई समस्या ही नहीं, कोई एक व्यवधान ही नहीं है। समझ रहे हो ना? ऐसे स्थल में भी यावत शब्द के साथ सुबंत का समास होने लगता तो फिर आपत्ति आती। तदापत्तिर निवारणाय अवधारणे अर्थे गम्यमाने एव यावत शब्द से समासः सुबंतेन सह, न तु अन्यस्मिन् अर्थे। यद्यपि यावत शब्दः परिमाणार्थकमेव द्योतयति, यद्यपि यावत शब्दः परिमाणार्थमेव बोधयति, तथापि अवधारण अर्थे इति सुनिश्चितं पाणिनिना। यद्यपि यावत शब्द जो है परिमाण अर्थ में प्रत्यय हो करके परिमाणार्थ का बोधक है, लेकिन परिमाण और अवधारण में अंतर है। अवधारण जो है एक सीमा में बंधा हुआ है, सीमार्थक बोधक है कहो, और वह सुनिश्चित कर देता है कि यावत अच्युत प्रणामः, अर्थात तावदेव श्लोकाः, यावद श्लोकाः तावदेव अच्युत प्रणामः। जितना श्लोक है उतना ही अच्युत को प्रणाम किया जा रहा है, कृष्ण को प्रणाम किया जा रहा है। तो ये एक निर्धारण हो गया श्लोक। यदि श्लोकमेव नास्ति तर्हि केन माध्यमेन वयं प्रणामः कुर्मः, है ना? किस तरह से हम प्रणाम करेंगे यदि है ही नहीं श्लोक? तो एक श्लोक निर्धारित कर दिया कि इतने श्लोक तक है, जितना श्लोक है उतना। वैसे ही अगर अवधारण अर्थ को स्वीकार नहीं करोगे तो अन्यस्मिन् स्थलेपि समासस्य आपत्तिः, तदापत्तिर निवारणाय अवधारणे इति पदम सूत्रे देयम्। समझ में आ रहा है? जी गुरुजी। अत्रापि नित्य समासः एव वर्तते वा? अत्रापि नित्य समासः एव वर्तते। कुत्र? अत्रापि यावन्तः श्लोकाः अस्मिन् पदेस्मिन् अपि नित्य समासः एव वर्तते वा? यावन्तः श्लोकाः तावदेव अच्युत प्रणामाः। तदेव यावत् शब्देन सह श्लोक इत्यस्य समासः, स्वेन पदेन विग्रहः, स्वेन पदेन समासः, स्वपद विग्रहः, अत्र अच्युत प्रणामाः भवति। यावन्तः श्लोकाः इत्यत्र स्वेन पदेन विग्रहः, स्वेन पदेन समासः, अत्रापि नित्य समासः वा? यावत् पदेन श्लोक इत्यस्य समासः भवति,
जी स्वेन पदेन समासः भवति अत्र यावन्तः श्लोकाः, यावन्तः श्लोकाः तावतेव अच्युत प्रणामाः। अत्र स्वे अन्य पदेन विग्रहः अन्य पदेन समासः इति तु अर्थरूपेण बोधः भवति, किन्तु अस्वपद विग्रह एव कोट्याम् आगच्छति अर्थदृष्ट्या, किन्तु अत्र विग्रहः भवति यावत् शब्देनैव साकं श्लोक इत्यस्य, तेनैव समासः, किन्तु अर्थदृष्ट्या श्लोक इति पदम् आगच्छति, श्लोक इति पदम् आगच्छति, अतएव अत्र अस्वपद विग्रह एव इति वक्तुं शक्यते। अतः मुख्यतया नित्य समासः एव वर्तते। अनित्य समासः जी स्वपद विग्रहोऽपि वर्तते, यतोहि यावत् शब्दस्य समासः श्लोक इत्यनेन भवत्येव। आम्। अग्रे यावदवधारणे यावन्ता श्लोकाः तावन्तो अच्युत प्रणामाः यावत् श्लोकम्। अग्रे सुप्रतिना मात्रार्थे सुप्रतिना मात्रार्थे सुप्रतिना मात्रार्थे सुप्रतिना मात्रार्थे अत्र अन्यत् सूत्रम् आगतं वा? अन्यत् जी जी गुरुजी। सुप्रतिना मात्रार्थे प्रतिना प्रति इति अव्ययपदम्, तर्हि सुबन्त प्रतिना इत्यनेन साकं समासः भवति मात्रार्थे गम्यमाने अर्थे सति। प्रति इत्यस्य समासः सुबन्तेन सह कदा? मात्रा अर्थे स्वीक्रियमाणे सति। उच्यतां किं लिखितम् अस्ति तत्सर्वम्? सुप्रतिना मात्रार्थे साकस्य लेशः साक प्रति। मात्रा यः अर्थः मात्रार्थः तस्मिन् मात्रार्थे, तर्हि लेशो नाम अभावः। लिस् अल्पी भावे धातुः वर्तते, लिस् अल्पी भावे यत्र अल्पी भावः भवति अभावः भवति तदेव लेशः इत्युच्यते। अर्थात अत्र लेशो नाम अभावः, अभावो नाम तत्र कश्चन परिसमाप्तिर्द्योतयति। अब साक लेशः, लेशः अर्थात साक का अभाव, तो यही लेश अभाव ही मात्रा के लिए, मात्रार्थक बोध के लिए उपस्थित हो रहा है। मात्रार्थक यहां पर क्या है? साक का लेश, तो लेश अर्थ ही मात्रार्थक होने के कारण प्रति के साथ साक का समास होगा। क्या लिखा है बोलो? सुप्रतिना मात्रार्थे साकस्य लेशः साक प्रति। साकस्य लेशः मात्रार्थे किम? सुबन्त प्रतिना योगे समासः भवति। सुबन्त का प्रति के साथ समास हो रहा है, लेकिन मात्रा अर्थ में ही वो समास होगा। 10 निमेषमेव अवकाशः। तत्र स्वयमेव गमिष्यति, अतएव 10 निमेषानन्तरं पाठावकाशः विधीयते। तो मात्रा अर्थ में ही, मात्रा अर्थे एव किं भवति? प्रति इत्यस्य कश्चन सुबन्त पदार्थेन सह समासः। यदि मात्रार्थं न स्वीक्रियते, मात्रार्थे किं, तर्हि किं लिखितं? पठतु। पठतु गजेन्द्रः।
मात्रार्थे किम वृक्षं प्रति विद्योतते विद्युत। यदि प्रति इत्यस्य अर्थः मात्रार्थे न स्वीक्रियते समासः एवमेव उच्यते सुप्रतिना, तर्हि सुप्रतिना योगे सुबन्तेन सह समासः इति संगच्छते, तर्हि मात्रार्थाभावे सति वृक्षं प्रति विद्योतते विद्युत् लक्षणेत्थं भूताख्यान विप्सासु प्रतिपरिणवः। अनेन सूत्रेण कर्म प्रवचनीय संज्ञा कर्म प्रवचनी युक्ते द्वितीया, यत्र द्वितीया भवति तत्र समासस्य प्राप्तिः। तर्हि मात्रार्थाभावे सति सर्वत्र प्रतियोगे अर्थात प्रतिना योगे सर्वत्रापि समासस्य प्राप्तिः अव्ययी भावस्य समासः तत्समास निवारणाय मात्रार्थे इति देयम्। अब मात्रार्थे जब आप पद देते हैं तो केवल और केवल मात्रा अर्थ में ही प्रति के साथ सुबंध का समास होगा। तो इसीलिए वृक्षं प्रति विद्योतते विद्युत इत्यत्र समासः न भवति अतएव अत्र कर्म प्रवचनी युक्ते द्वितीया इत्यनेन द्वितीया संगच्छते, इसलिए वृक्षं प्रति विद्योतते विद्युत ये प्रयोग बन जाता है। अन्यथा यहाँ पर भी समासस्य प्राप्ति बनी ही हुई है, उसको कोई नहीं रोक सकता यदि मात्रा अर्थ स्वीकार नहीं करोगे तो। बोलो। सुप्रतिना मात्रार्थे शाकस्य लेशः शाक प्रति मात्रार्थे किम वृक्षं प्रति विद्युतते विद्युत। अगला सूत्र है अच्छ शलाका संख्यायाः परिडा। किम गुरुजी वदतु। हेलो। पृच्छति। बोधिन्याम एका पंक्ति वर्तते या न या अबोधः यः ध्वनिः न आयाति, सम्यक् वदतु उद्घाट्य। तत्तबोधिन्याम एका पंक्ति वर्तते यः अबोधः यः सुवित्य अनुवर्तमाने पुनः शुभ ग्रहणम अव्यय निवृत्त्यर्थम इति ध्वन्यान्य उदाहरति इति। शुभामंत्रिते परांगवत्सरे जी शुभामंत्रिते परांगवत्सरे इत्यनेन सूत्रेण सुपित्यस्य अनुवृत्तिः आगच्छत्येव। तर्हि पुनः सुपित्यस्य ग्रहणं किं तात्पर्यं किं लिखितं, पुनः पठतु। सुवित्य अनुवर्तमाने पुनः शुभ ग्रहणम अव्यय निवृत्त्यर्थम इति। अव्यय निवृत्त्यर्थम यतो हि शुभामंत्रिते परांगवत्सरे इत्यनेन सूत्रेण सुपित्यस्य अनुवृत्तिरागच्छत्येव। तर्हि तन्निवृत्तिरागत्ये आगम्यमाने पुनः अत्र सुप्रतिना मात्रार्थे इत्यस्मिन् सूत्रे सुग्रहणम् अव्ययं विभक्ति समीप समृद्धि इत्यनेन अव्यय इति पदस्य अनुवृत्तिर विरामः, अर्थात तन्निवृत्तिर निराकरणाय, उसकी निवृत्ति के लिए ही शुभ ग्रहण किया गया है। ठीक है ना, अव्यय ग्रहण की निवृत्ति के लिए ही शुभ ग्रहण किया गया है। ध्वनि इत्तु न उदाहरति। अग्रे लिखति ध्वनि इत्तु न उदाहरति। ध्वनि जी ध्वनि अत तु न उदाहरति। सुवित्यनुवर्तमाने पुनः शुभ ग्रहणम अव्यय निवृत्त्यर्थम इति ध्वनि अत नुदाहरति न उदाहरति। हाँ न उदाहरति, इसलिए अत्र न उदाहरति, यहाँ उदाहरण नहीं दे रहे हैं। साकम प्रति इति यही साकस्य लेसा साक प्रति। हाँ साकस्य लेसा साक लेसा वदतु। लेस इति पदः मात्रा विवक्षेदार्थः। लेस इति मात्रा विवक्षेदार्थः। मात्रा तत्तु पूर्वमेव उक्तम्। लेस इत्यस्य तात्पर्यमेव लिस् अल्पी भावे लेशः घञ् प्रत्ययन्तः लेसनं लेशः। तो लेशः इत्यस्य तात्पर्यम् अभावः, तस्य मात्रार्थकत्वेन स्वीक्रियते। अत्रैव लेशः मात्रार्थकः। आमाम् आगतः, सम्यक्तया आगतः। अग्रे अग्रे अक्षशलाका संख्या परिडा। अक्षशलाका संख्या परिणा स्वभविता।
अस्तु। आम् अच्छ शलाका संख्या परिडा स्वभविता इति वदामि, न श्रूयते?